नमो भगवते वासुदेवाय। श्रीशुक उवाच एतावानेव भूबलयस्य सन्निवेशप्रमाणलक्षतो व्याख्यातः। एतेन हि दिवो मण्डलमानन्तद्विध उपदिशन्ति यथा द्विदलयोर्निष्पावादीनां ते अन्तरेणान्तरिक्षं तदुभयसन्धितम्। यन्मध्यगतो भगवांस्तपतां पतिस्तपन आतपेन त्रिलोकीं प्रतपत्यवभासयत्यात्मभासा स एष उदगयन दक्षिणायन वैशुवत संज्ञाभिर्मान्द्यशैघ्र्यसमानाभिर्गतिभिः आरोहणावरोहणसमानस्थानेषु यथा सवनमभिपद्यमानो मकरादिषु राशिष्वहोरात्राणि दीर्घह्रस्वसमानानि विधत्ते। यदा मेषतुलयोर्वर्तते तदा होरात्राणि समानानि भवन्ति। यदा वृषभादिषु पञ्चसु च राशिषु चरति तदाहान्येव वर्धन्ते। ह्रसति च मासि मास्येकैका घटिका रात्रिषु। यदा वृश्चिकादिषु पञ्चसु वर्तते तदा होरात्राणि विपर्ययाणि भवन्ति। यावद्दक्षिणायनमहानि वर्धन्ते यावदुदगयनं रात्रयः। एवं नवकोटय एकपञ्चाशल्लक्षाणि योजनानां मानसोत्तरगिरिपरिवर्तनस्योपदिशन्ति। तस्मिन्नैन्द्रीं पुरीं पूर्वस्मान्मेरोर्देवधानीन्नाम दक्षिणतो यां यां संयमनेन्नाम पश्चाद्वारुणीं निम्लोचनीन्नाम उत्तरतः सौम्यां विभावरीन्नाम तासूदयमध्याह्नास्तमयनिशीथानीति। भूतानां प्रवृत्तिनिवृत्तिनिमित्तानि समयविशेषेण मेरोश्चतुर्दिशम्। तत्रत्यानां दिवसमध्यङ्गत एव सदादित्यस्तपति सव्येनाचलन् दक्षिणेन करोति। यत्रोदेति तस्य समानसूत्रनिपाते निम्लोचति यत्र क्वचन स्यन्देनाभितपति तस्य हैष समानसूत्रनिपाते प्रस्वापयति तत्र गतं न पश्यन्ति ये तं समनुपश्येरन्। यदा चैन्द्रियाः पुर्याः प्रचलते पञ्चदश घटिकाभिर्याम्यां सपादकोटिद्वयं योजनानां सार्धद्वादशलक्षाणि साधिकानि चोपयाति। एवं ततो वारुणीं सौम्यामैन्द्रीं च पुनस्तथान्ये च ग्रहाः सोमादयो नक्षत्रैः सह ज्योतिश्चक्रे समभ्युद्यन्ते सह वानिं लोचन्ते। एवं मुहूर्तेन चतुस्त्रिंशल्लक्षयोजनान्यष्टशताधिकानि सौरो रथस्त्रयीमयोऽसौ चतसृषु परिवर्तते पुरीषु। यस्यैकञ्चक्रं द्वादशारं षण्णे मित्रिणाभिसंवत्सरात्मकं समामनन्ति। तस्याक्षोमेरोर्मूर्धनि कृतो मानसोत्तरे कृतेतरभागो यत्र प्रोतं रविरथचक्रं तैलयन्त्रचक्रवद्भ्रमन्मानसोत्तरगिरौ परिभ्रमति। तस्मिन्नक्षे कृतमूलो द्वितीयोऽक्षस्तुर्यमानेन संमितस्तैलयन्त्राक्षवद्ध्रुवे कृतो परिभागः। रथनीडस्तु षट्त्रिंशल्लक्षयोजनायतस्तत्तुरीयभागविशालस्तावान् रविरथयुगो यत्र हयाश्छन्दो नामानः सप्तारुणयोजिता वहन्ति देवमादित्यम्।
पुरस्तात् सवितुररुणः पश्चाच्च नियुक्तः सौत्ये कर्मणि किलास्ते तथा बालखिल्या ऋषयोऽङ्गुष्ठपर्वमात्रा 60 पुरतः सूर्यं सूक्तवाकाय नियुक्ताः संस्तुवन्ति तथान्ये च ऋषयो गन्धर्वाप्सरसो नागाग्रामण्यो यातुधाना देवा इत्येकैकशो गणाः 7 मासि भगवन्तं सूर्यमात्मानं नानानामानं पृथङ् नानानामानः पृथक् कर्मभिर्द्वन्द्वशमुपासते लक्षोत्तरं 1,9,00,000,000 भूवलयस्य क्षणेन सगव्योत्युत्तरं 2,000,000,000 स भुङ्क्ते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे ज्योतिश्चक्रसूर्यरथमण्डलवर्णनं नामैकविंशोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।